श्रीशनैश्चर्यरक्षास्तवः नारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं शरीरनाम्बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं शरीरनाम्बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं शरीरनाम्बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं शरीरनाम्बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं शरीरनाम्बलैर्युतां सुखे पुत्रे चिरायुश्च
स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु। शरीरमे हृदयं पातु नाभिं सनश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः। रक्षामेतां पठे नित्यं शरीरनाम्बलैर्युतां। सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु। शरीरमे हृदयं पातु नाभिं सनश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः। रक्षामेतां पठे नित्यं शरीरनाम्बलैर्युतां। सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु। शरीरमे हृदयं पातु नाभिं सनश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः। रक्षामेतां पठे नित्यं शरीरनाम्बलैर्युतां। सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु। शरीरमे हृदयं पातु नाभिं सनश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः। रक्षामेतां पठे नित्यं शरीरनाम्बलैर्युतां। सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु। शरीरमे हृदयं पातु नाभिं सनश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः। रक्षामेतां पठे नित्यं शरीरनाम्बलैर्युतां। सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः।
ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठ निवह श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलैर्युतां सुके पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठ निवह श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलैर्युतां सुके पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठ निवह श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलैर्युतां सुके पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठ निवह श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलैर्युतां सुके पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठ निवह श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलैर्युतां सुके पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा
धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठ निवह श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलैर्युतां सुके पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठ निवह श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलैर्युतां सुके पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठ निवह श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलैर्युतां सुके पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठ निवह श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलैर्युतां सुके पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो में भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठ निवह श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलैर्युतां सुके पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः
धीरः सनश्चरश्चेमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं शरीरनाम्बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। इति श्री शनैश्चररक्षास्तवः श्री शनैश्चरार्पणमस्तु। ओम शनैश्चराय नमः।